साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तं वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः, संस्कृत मातुः योग्यतमदायदाः, संस्कृत ज्ञानधारायाः प्रवाहे भगीरथायमानाः मित्रवर्याः, दार्शनिकाः, गवेषकाः, भगवद्विधानं विदुषां साक्षात् आशीर्वादेन शारदाम्बिकायास्य कृपाकटाक्षेण व्यासश्री परिवार पक्षतः राष्ट्रीय गवेषणा केंद्र पक्षतश्च ज्ञानदीप शतव्याख्यानमालायाः आयोजनं भवति। शतव्याख्यानमालायाः तृतीय पुष्पं भवति अस्माकं भारतीय ज्ञान परंपरा। भारतीय ज्ञान परंपरा मुररीकृत्य अस्माकं व्याख्यानं चलति। तत्र येषु बिन्दुषु चर्चा अपेक्षते तेषां बिन्दूनामेव चर्चा तत्र भवति। अद्य अस्माकं प्रार्थनाम् अङ्गीकृत्य परम पावन विश्वनाथ क्षेत्रात् समागताः सन्ति वरिष्ठाः वैयाकरणाः आचार्याः सुधाकर मिश्र महोदयाः। इमे तु शाब्दिकाः पातंजल दर्शने शब्दशास्त्रे योगे च दक्ष्याः। बहुषु विषयेषु आचार्याणाम् अव्याहता गतिः अस्माभिः दृष्टा एव। अद्य प्रसंगक्रमेण आचार्यः अस्माकं पुरतः एकस्य विशिष्ट विषयस्य चर्चा करिष्यन्ति। भारतीय ज्ञान परंपरायाः संरक्षणे नारीणां योगदानम्। वस्तुतः नारी भवति प्रकृतिस्वरूपा एवं प्रकृतिः यदा खिन्ना भवति सम्पूर्णं जगत् नष्टीभवति। यदा सा प्रसन्ना भवति सर्वत्रैव अमृतवर्षा भवति। अस्तु, शास्त्रीय परंपरां उररीकृत्य कथं नारीणां योगदानं किं वा नारीभिः करणीयं तस्मिन् विषये चर्चा भविष्यति। अहम् आचार्यान् सर्वान् च अभिवन्दे। इदानीं कार्यक्रमस्य प्रारम्भः भविष्यति। आचार्य दुर्गाशरणरथ महोदयाः वैदिकमङ्गलम् उपस्थापयिष्यन्ति। प्रमोद मिश्रवर्याः आचार्याः अस्माकं सर्वेषां गुरवः। स्वागतं दास्यन्ति प्रशांत कुमार महला महोदयाः अत्यंत सुहृद्वर्याः। संयोजनं करिष्यन्ति। अद्य सत्पति महोदयाः अस्माकं ये आचार्याः ते तु नागमिष्यन्ति। तेषां तु शरीरे अस्वस्थता अस्ति, ऑपरेशन जातमिति तैः उक्तम्, अतः आगमिष्यन्ति। अस्तु, तेषाम् आशीर्वादः अस्ति एव। पण्डा महोदयाः आगमिष्यन्ति। अपि च अहं तु पश्यामि अत्र बहवः विद्वांसः सन्ति। अस्तु, आगच्छन्तु। ज्ञानधारायाः अमृतं पिबामः। दुर्गाशरणरथ सम्प्रार्थ्यन्ते। वैदिकमङ्गलम् उपस्थापयन्तु। तथा प्रशांत कुमार महला महोदय कार्यक्रमम् अग्रे सारयिष्यन्ति। श्री गुरुभ्यो नमः। हरिः ओम्। धातारातिः प्रजापतिर्निधिपा देवो अग्निः
त्वष्टा विष्णुः प्रजया सग्गोरराणो यजमानाय द्रवीणं दधातु सुगावो देवाः सदना अकर्मय आजग्मे दग्गो सवनञ्जुषाणाः भरमाना वहमाना हवेग्गुष्यश्मे धत्तवसवो वसूनि यां आवाह उषतो देवदेवाग्गस्तान् प्रेरयस्वे अग्ने सधस्थे चक्षिवाग्गो सः पपिवाग्गो सश्च विश्वे घर्मग्गस्वरा तिष्ठतानो हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अभिमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषाम् आचार्याः प्रातस्मरणीयाः गुरवः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरेकृष्ण सत्पथि महोदयाः येषाम् आशीर्वचनेन येषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति तेषाम् आदौ कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि अभिवन्दनं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अस्मिन् कार्यक्रमे अपरे ये भवन्ति अस्माकं गुरवः कविकोकिलाः विद्वत्तल्लजाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः तेषां भवन्तः श्रुतवन्तः प्रतिरविवासरं ते यथा समयम् आगत्य कविता माध्यमेन उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहरन्ति इति हेतोः तेषां गुरुपादानाम् अत्र कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि तेषाम् अभिवन्दनं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः ते वस्तुतः छात्रवत्सलाः यत्र कुत्रापि निवसन्तु नाम यत्किमपि कुर्वन्तु नाम प्रतिरविवासरं नूतनं विषयम् आनीय अत्र छात्राणाम् उपकारार्थम् अत्र उपस्थापयन्ति। अस्मिन् प्रसंगे अद्य ते आहूतवन्तः तत्र सुधाकर मिश्र महोदयान् तेषाम् अद्य आलोचनायाः विषयः वर्तते तत्र भारतीय ज्ञान परंपरायाः संरक्षणे नारीणां योगदानं वयम् अग्रे शृणुमः। अतः कार्यक्रमस्य प्रारम्भे अस्माकं समन्वयक महोदयानां कृते अहं साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं ये शृंगेरी प्रदेशतः प्रतिरविवासरं वैदिक मंगलाचरणम् उपस्थापयन्ति ते भवन्ति अस्माकम् अनुजकल्पाः दुर्गाशरण रथ महोदयाः तेषामपि अत्र कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि अभिनन्दामि। महदिदं सौभाग्यम् अद्य ये अस्माकम् आधारपुरुषरूपेण अत्र राराजन्ते ते वस्तुतः शाब्दिकः वैयाकरणाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमः यथा भवन्तः श्रुतवन्तः अस्माकं समन्वयक महोदयाः तेषां विषये अत्र उपस्थापितवन्तः। आसाम प्रदेशे नलबाड़ी इत्याख्ये स्थाने भास्कर वर्मा संस्कृत अपि च प्राचीन विद्याध्ययन केन्द्रस्य व्याकरण विभागस्य तत्र उपाचार्याः इमे भवन्ति विभागीय प्रमुखाः अपि संकाय प्रमुखाः अपि इमे भवन्ति। अस्माकम् आमन्त्रणं स्वीकृत्य अद्य ते अत्र उपस्थिताः सन्ति। तेषाम् आलोच्य विषयः अद्य वर्तते भारतीय ज्ञान परंपरायाः संरक्षणे नारीणां योगदानं
भवन्तः यथा श्रुतवन्तः नार्जय भवन्ति प्रकृतिस्वरूपा। तत्र प्रकृतिः विभिन्नरूपेण अस्माकं सम्मुखे उपस्थिताः भवति। अस्मिन् विषये वयम् अद्य शृणुमः। प्रकृति यदि विमुखा भवति तर्हि सृष्टिः अवश्यमेव नाशं गमिष्यति, इत्यत्र नास्ति सन्देहस्य लेशः। अस्तु, तर्हि इदानीं वयं प्रकृतम् अनुसरामः। अद्य अत्र उपस्थितानां समेषां स्वागतीकर्तुम् अस्माकम् आचार्याः अत्र सन्नद्धाः सन्ति। प्रमोदचन्द्र मिश्र महोदयः इदानीम् आचार्याः अनुरुध्यन्ते अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहरन्तु इति। आचार्याः। जॉइन नकला में प्रॉब्लम हिचकिचाता है। ठीक है, ठीक। अस्तु, तर्हि अस्माकम् आचार्याः केनचित् कारणवशात् अत्र अनुपस्थिताः सन्ति। तर्हि वयं साक्षात् विषयप्रवेशं कुर्मः। इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् डॉक्टर सुधाकर मिश्र महोदयान् भवन्तः कृपया भवतां विषयम् उपस्थापयन्तु इति। आचार्य। सर्वेभ्यो नमो नमः। श्रूयते? श्रूयते। सुविशालं निजं देशं विशालां संस्कृतिं निजां विशालं निज साहित्यं भूयो भूयो नमाम्यहम्। महर्षि वेदव्यास देवराष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य व्यासायन ट्रस्ट परिचालितस्य व्यासश्री शतज्ञान दीपमालायाः तृतीय पुष्पे भवतां समेषां सुस्वागतम्। परमादरणीयाः सर्वासां विद्यानां स्थानानि भारत राष्ट्रस्य नैकेषां विश्वविद्यालयानां कुलपतयः बहूनां शास्त्राणां निर्मातारः मौलिक तत्त्वोपदेष्टारः सर्वेषां पूजास्थानानि अनेकेषां जीवन जीविकानां च दातारः साहित्य अकादेमी नवदेहल्याः मान्याः सदस्याः स्वनामधन्याः येषां ज्ञानधारा निरन्तरम् अस्मान् प्रचोदयति एवं भूताः प्रोफेसर हरे कृष्ण सत्पथि महाभागाः तत्र शल्यचिकित्साकारणात् अद्य गुरुचरणानां साक्षात् दर्शनं तु नास्ति, परन्तु आशीर्वादः विद्यते। तत्रैव कार्यक्रम संयोजकाः रायगंज विश्वविद्यालयस्य संस्कृत विभागस्य आचार्याः प्रौढाः शाब्दिकाः इतोपि कर्मकुशलिनः अस्माकम् अग्रजाः प्रोफेसर प्रशांत कुमार महला महाभागाः एतावत् निरन्तरं स्वकर्मणि सम्पृक्ताः भवन्ति। कार्यक्रमम् इमं संयोजयन्ति प्रति रविवासरं। तथैव विशिष्टाः काव्यविदः नैकेषु काव्यशास्त्र कविता रचना कृति तत्वेषु विचक्षणाः आशु कवयः अनुकूल पद प्रदानेन जनप्रिय शब्द प्रयोगेण आह्लाददातारः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य प्रोफेसर प्रमोदचन्द्र मिश्रवर्याः अस्य सम्पूर्णस्यापि कार्यजातस्य प्रकल्पयितारः अग्रजाः प्राक् सहकर्मिणः वर्तमान काले केन्द्रीय संस्कृत विश्वविद्यालयस्य अंगीभूते राधा माधव आदर्श संस्कृत महाविद्यालयस्य प्राचार्याः कर्म कुशल कर्म निपुणाः शतप्रेरकाः जनानां कल्याणकल्पकाः छात्राणां शुभचिन्तकाः शोधार्थी छात्राणां शोध प्रेरकाः
सर्वेष्वपि कर्मसु संगति संधातकाः डॉक्टर बुद्धेश्वर षडंगी वर्याः एषां विषये तु किं वदामि, अस्माकं जीवने एतेषां महत् योगदानम् अस्ति। यतो अस्माकम् अत्र प्रवेशः तस्मिन् काले तु लेशमात्रमपि ज्ञानं नासीत्, तर्हि एते बहुधा प्रोत्साहनं प्रदाय मां तत्र अग्रे नीतवन्तः। तत्र शब्दगम्यः तत्र अनुभवः नास्ति, अनुभवगम्यः एव अस्ति, शब्देन तस्य विवरणं कर्तुम् असमर्थः। तथैव अन्ये मङ्गलवाक्करतारः विद्वांसः, समुपस्थिताः विद्वद्वरेण्याः तथा च शोधच्छात्राः। अद्य भारतीय ज्ञान परम्परामधिकृत्य विशिष्ट व्याख्यानमालाक्रमे भारतीय परंपरा संरक्षणे नारीणां योगदानम् इति विषयम् अधिकृत्य किञ्चित् वक्तुमीहे। मान्याः, एकः नियमः अस्ति, वाक्यार्थज्ञाने पदार्थज्ञानं कारणं भवति। तर्हि अस्माकं विषये भारतीय परंपरायाः संरक्षणे नारीणां योगदानम् इत्यत्र भारतीयं पदम् एकं, परंपरा इति द्वितीयं पदं, संरक्षणम् इति तृतीयं पदं, नारी इति चतुर्थं पदं, पुनः योगदानम् इति पञ्चमं पदं। यतोहि वयं वैयाकरणाः आदौ तत्र प्रत्येकमपि सूत्रे तत्र कानि कानि पदानि भवन्ति तेषां विवेचनं भवति, तथैव अत्रापि। तर्हि भारते नानारूपेण भारतीय शब्दस्य व्युत्पत्तिः, भारते जातः भारतीयः, भारते भव भारतीयः, भारते विद्यमानः भारतीयः, तच्च भारतं भरतेन चिह्नितं भारतं, प्रोक्तं च हेमाहवं दक्षिणं वर्षं भरताय ददौ पिता, तस्माच्च भारतं वर्षं तस्य नाम्ना महात्मनः इति रूपेण तत्र इयं तत्र अनादि परंपरा भारत राष्ट्रस्य अस्ति। तस्यैव अपरं नाम जम्बूद्वीप इति, इतोपि भरतस्य गोत्रापत्यं भारतमिति। तर्हि वयं सर्वे राज्ञः भरतस्य पुत्र पौत्ररूपेण विराजमानः स्मः। द्वितीयं पदं तत्र परंपरा शब्दः, परम अतिशयेन प्रीणाति पिपूर्ति वा परंपरा, परम परम गच्छति इति परंपरा। तत्र प्रीप्रीतौ एकः धातुः, प्री प्रीं व्यायामे इति द्वितीयः धातुः, उभाभ्यां धातुभ्यां यदि अच प्रत्ययस्य निष्पत्तिः भवति तर्हि स्त्रीत्व विवक्षायां परंपरा अयं शब्दः सिद्ध्यति। पुनः संरक्षणमिति, संरक्षणं नाम पालनं, रक्ष इत्यस्मात् धातोः लिटु प्रत्यये सति संरक्षण शब्दस्य सिद्धिर्भवति। संरक्षणं नाम तत्र पालनं कश्चित् करोति, निरन्तरेण निर्वहति इत्यर्थः। पुनः अत्र एकः शब्दः विचारणीयः, नारी शब्दः। तत्र अस्माकं भारतीय समाजे नारी इति पदं कुत्र व्यवह्रियते, अयमपि एकः विचारणीयः पक्षः। यद्यपि बने भगवता पाणिनिना अष्टाध्याय्यां तत्र बहुविधानि सूत्राणि निर्मितानि, तेषु सूत्रेषु तत्र अष्टौ प्रत्ययाः स्त्रीबोधक प्रत्ययाः विद्यन्ते। इतोपि स्त्रीबोधक प्रत्यय रहिताः अपि शब्दाः स्त्रीलिंग विशिष्टाः शब्दाः, यथा मातृशब्दः। एवमेव अन्ये अपि शब्दाः विद्यन्ते। ननन्द्रि शब्दः, तत्र स्त्रीबोधक प्रत्ययः नास्ति, ततोपि तत्र स्त्रीत्वं राजते। अस्तु, तर्हि नारी इत्युक्ते स्त्री प्रत्यय विशिष्टत्वं, नारीत्वम् अथवा कापि भिन्ना वा परिभाषा। इतोपि अस्माकम् आचार्यस्य या दृष्टि
मया अनुभूता तेषां दृष्टि न हि केवलं मनुष्यं प्रत्येव अपितु तत्र जड़ पदार्थे तथा अचेतन पदार्थे सर्वत्रैव कथं तत्र लिंगस्य गतिः भवेत् ते सर्वान् अपि पक्षान् नीत्वा सूत्रमाध्यमेन प्रदर्शितवन्तः। तत्र अचेतन पदार्थे यथा खट्वा इति पदम्, इतोपि अन्य पदार्थे संफला, तर्हि ते तत्र प्राणिमात्रम् एव अधिकृत्य औषधि विशिष्टं माने पदम् अधिकृत्य इतोपि बहुषु शब्देषु कथं नारीत्व व्यवहारः भवति स्त्रीत्व व्यवहारः भवति ते आलोचितवन्तः। तत्र यथा विचारणीयः एकः पक्षः अस्ति, वयं तत्र एकः वृक्षः भवति तस्य कृते पुल्लिङ्गे इति व्यवहारः अस्माभिः क्रियते, परन्तु वृक्ष इत्यत्र यत् पत्रं भवति तस्य पत्रस्य लिङ्गं नपुंसकलिङ्गं भवति, वृक्ष इत्यस्य याः शाखाः भवन्ति ताः सर्वाः अपि स्त्रीलिङ्गे, इतोपि यन्मूलं भवति तस्य तत्र लिङ्गं नपुंसकलिङ्गं। तात्पर्यं शरीरे यानि यानि अङ्गानि विद्यन्ते तानि सर्वाण्यपि विचित्रलिङ्ग संघटितानि। तर्हि एकस्मिन्नेव शरीरे प्रति अङ्गं यदि लिङ्गं भिन्नं भिन्नं तर्हि तत्र कथं पुंस्त्व स्त्रीत्व नपुंसकत्व व्यवहारः संगच्छेत्। अयमपि एकः विचारणीयः पक्षः। पुनः लौकिकं यल्लिङ्गं शास्त्रीयं यल्लिङ्गं व्यवहारिकं यल्लिङ्गं तत्र नाना प्रकारेण चर्चाः विद्यन्ते। तत्र अन्ते लिङ्गम् अशिष्यं लोकाश्रयत्वात् लिङ्गस्य इति वचनम् उद्धृत्य आचार्येण प्रोक्तं तत्र शास्त्रेण लिङ्गानां बन्धनं न सम्भवति। लोके यथा तत्र बाहुल्येन प्रयोगः तेषां शब्दानां तथैव साधनं प्रतिपादनं प्रक्रिया च सम्पादनीया। यतोहि तत्र दारा शब्दः नित्यं तत्र पुल्लिङ्गे एव, अर्थस्तु स्त्रीलिङ्गे, परन्तु शब्दस्य प्रयोगः पुल्लिङ्गे। तथैव अयं नारी शब्दः प्रकृतम् अनुसरामः। इदानीं नारी शब्दस्य कृते तत्र व्युत्पत्तिः का इति आदौ विचार्यते। किं नरस्य स्त्री नारी न सम्भवति। तर्हि बहुधा विचारणेन तत्र नारी पदस्य व्युत्पत्तिं नुः धर्म्या नारी नरस्य धर्म्या नारी इति व्यवहारः। तत्र अत्रापि विचारणीयः पक्षः धर्म्य पदार्थः अत्र कः अस्ति। यतोहि नुः धर्मः नुः धर्म्या नारी नरस्य धर्म्या नारी कथं तत्र संगतिः। यतोहि इयं नारी तत्र आदौ बाला कुमारी, पुनः तत्र वधू, पुनः अन्ते तत्र स्त्री प्रत्यय प्रकरणे अपि यदा अन्तिमं सूत्रम् आगच्छति तदा एव एकं गणसूत्रम् आचार्येण निर्मितं नृ-नरयोर्वृद्धिश्च। तर्हि नृ इति शब्दात् ङीनि तथा च नर इति शब्दात् ङीन् प्रत्यये कृते किं भवति, उपधा वृद्धौ शक्त्यां नारी शब्दस्य सिद्धिर्भवति। तर्हि मया यद् अनुभूतं नारी इत्यस्य कृते तत्र नुः धर्म्या नरस्य धर्म्या कदा आगच्छति, तर्हि विवाहानन्तरमेव। यतोहि यावत् विवाहः न भवति तावत् पर्यन्तं पुरुषेषु नारीषु वा पूर्णता न आगच्छति। लौकिक जगति यदि कश्चित् सन्यासी अस्ति तर्हि तस्य मार्गः भिन्नः। तस्य कृते तत्र जागतिकः प्रपञ्चः न बाधते,
परन्तु कश्चित् गृहस्थः यावत् पर्यन्तं तत्र संस्कारेषु अन्यतमः संस्कारः विवाह संस्कारः यावत् पर्यन्तं न सम्पद्यते इतोपि तत्र लोके तिष्ठति तावत् पर्यन्तं तस्य यथार्थ अस्तित्वं नागच्छति। नरस्य भवति नार्यः वा भवतु, तर्हि नुः धर्मः नरस्य नुः धर्मा नारी नरस्य धर्म्या नारी इयम् एव व्युत्पत्तिः तत्र अनुकूला। तस्य तात्पर्यं नारीणां योगदानम् इत्युक्ते तत्र यद्यपि बाहुल्येन अयं प्रयोगः, यतोहि यदि तत्र सा विवाह इत्यादि क्रिया संपन्ना भवति तर्हि इतोपि बलविशिष्टा भवति। तदनन्तरं कस्याः अपि परम्परायाः संरक्षणे तस्याः योगदानं तत्र निर्भयेन भवति, तत्र भयं न भवति, लोकनिन्दायाः अवसरः न भवति। यतोहि जनाः कथयन्ति अस्य पतिः अपि इच्छति, पारिवारिकाः अपि इच्छन्ति, अतः सा इदं कर्म सम्पादयति, तर्हि सा संरक्षणे किं भवति तत्परा भवति। तर्हि नारीपदेन एवमेव यदि चिन्तनं स्यात् तर्हि परम् एव। तर्हि नारीणां योगदानम् इति विषयः आदौ विचारणीयमत्र। भारतीया परंपरा का अस्ति यस्याः संरक्षणम् अपेक्षते। तर्हि भवन्तः पश्यन्तु, प्रायः अस्माकं संस्कृतक्षेत्रे याः चर्चा गोष्ठ्यः भवन्ति, प्रायशः तत्र वेदाद् आरभ्य अद्यावधि पर्यन्तं याः रचनाः विद्यन्ते ताः अधिकृत्य एव विचाराः भवन्ति। हिंदू पक्षम् अधिकृत्य प्रायशः विचाराः भवन्ति, परन्तु अस्माकं मनसि वारं आगच्छति तर्हि अस्माकं भारतराष्ट्रं धार्मिक परंपरा विशिष्टं राष्ट्रं। तत्र हिंदू जैन बौद्ध सिख यवन संबद्धाः अत्र किं भवन्ति, एते अपि यत्र जीवनं यापयन्ति। इतोपि अस्माकं आदौ तत्र काः परंपराः, तर्हि धार्मिक परंपराः हिंदू जैन बौद्ध सिख यवन संबद्धाः। इतोपि तत्र पर्वणां परंपरा, भारतीया संस्कृति अस्ति, भारतीया परंपरा अस्ति, सा परंपरा पर्व विशिष्टा परंपरा। यतोहि तत्र होली, दीपावली, दुर्गा पूजा, गणेश पूजा, गणेश चतुर्थी, ईद, क्रिसमस इत्यादीनि पर्वाणि यत्रापि राजन्ते, परिपालितानि च भवन्ति। पुनः संस्कार परंपरा, संस्कारो नाम तत्र आत्मशरीरान्यतरनिष्ठो विहित क्रियाजन्योतिशय विशेषः संस्कारः। तात्पर्यम् आत्मनः शुद्धि तथा शरीरस्य शुद्धि येन माध्यमेन भवति, तस्य कृते संस्कार इति पदस्य व्यवहारः भवति। ते संस्काराः यथा गर्भाधानं पुंसवनं, सीमन्तोन्नयनं, जातकर्म, नामकरणं, निष्क्रमणम्, अन्नप्राशनं, चूर्णाकरणं, करणभेदाः, विद्यारंभ, उपनयनं, वेदारंभ, केशान्तः, तात्पर्यं गोदानमपि अपरं नाम, समावर्तनं, विवाहः, अन्त्येष्टि इत्यादि रूपेण तत्तद् स्मृतिषु इमानि नामानि प्राप्यन्ते। पुनः एतेषु संस्कारेषु विवाह संस्कारः अपि नानाविधाः, यतोहि तत्र तस्य अष्टौ भेदाः। पुनः आध्यात्मिकी परंपरा अस्ति, सा च आध्यात्मिकी परंपरा योग ध्यान साधनानां, योग परंपरा, ध्यान परंपरा, साधना परंपरा। इतोपि अर्चना पूजनादि परंपराः। अर्चना पूजनादि इत्युक्ते नित्य नैमित्तिक अनुष्ठानानि, नित्य नैमित्तिक प्रायश्चित्तो अनुष्ठानानि, तेषु प्रतिदिनं या पूजा, विशिष्ट पर्वणि संबंधिनी या पूजा इत्यादि रूपेण आसां किं भवति, ग्रहणं भवति। पंचमहायज्ञाः, पंचसूना गृहस्थस्य, तत्रापि अतिथिदेवो भव, तत्र या परंपरा, तत्र नारीणां महती भूमिका। इतोपि आदौ तत् ज्ञानं भवेत्, अस्माकं भारतीया का परंपरा अस्ति,
तदनन्तरं तासां परम्पराणां संरक्षणस्य के उपायाः। पुनः अत्र विचारणीयः एकः पक्षः। अस्माकं या भारतीया संस्कृति विद्यते सा संस्कृति का अस्ति, अयमपि एकः विचारपक्षः। संस्कृति इत्युक्ते एकेन शब्देन एकस्य अर्थस्य उपादानं न सम्भवति। मया बहुधा अधीतं, बहुधा च अन्वेषितं, परन्तु संस्कृति इति पदस्य तत्र एकः अर्थः एवं न लभ्यते। यथा घटः, घटः इत्युक्ते कम्बुग्रीवादिमान् पदार्थः इति ज्ञानं भवति, तथा संस्कृति पदस्य एवं ज्ञानं नास्ति, एवं उपलब्धिरपि नास्ति। तर्हि संस्कृति इत्यस्य अर्थः कः, अयम् अपि पक्षः तत्र विचारणीयः। तर्हि अस्माभिः किमपि परिकल्पितं, परन्तु ततः प्राक् किमपि तो वक्तव्यमस्ति। संस्कृति इत्युक्ते तत्र भारतीया संस्कृति तत्र आध्यात्मिक संस्कृति अस्ति, विविधता पूर्णा संस्कृति अस्ति, सहिष्णुता पूर्णा संस्कृति अस्ति, इतोपि तत्र परम्परा समृद्धिदायिनी संस्कृति अस्ति। इयं संस्कृति तत्र धर्मं जातिं वा समानरूपेण किं करोति, आदरं करोति। अस्यां संस्कृतौ त्यागस्य किमस्ति, प्राधान्यमस्ति। यतोहि त्यागाश्रया स्वर्गमुपाश्रयन्ते, त्यागेन हीना नरकं व्रजन्ते, न हि त्यागिनां किञ्चित् साध्यमस्ति, त्यागेन सर्वाणि व्यसनानि हन्ति। तर्हि त्यागपूर्वकं यद् जीवनं, यतोहि अस्माकं तत्र उपनिषद् वदति तेन त्यक्तेन भुञ्जीथाः मा गृधः किंचित् धनं। तात्पर्यं त्यागपूर्णा अस्माकं भारतीया संस्कृतिः अस्ति। इतोपि इयं संस्कृति जीवनं प्रति वैज्ञानिकी दृष्टिकोणं ददाति, आध्यात्मिक प्रवृत्तिं प्रति अद्भुतं प्रेरणां समन्वयं च स्थापयति। इयं संस्कृति कुतः आरब्धा एवं कापि परिकल्पना नास्ति, अपि तु अनादिकालतः एव इयं संस्कृति प्रचलमाना अस्ति। परन्तु तस्याः संस्कृतेः अस्तित्व प्रतीतिः कथं? यथा वायुलक्षणं कुर्वता अन्नं भट्टेन प्रोक्तं, तत्र रूपरहित स्पर्शवान् वायुः इति लक्षणं वायोः। पुनः प्रतीतिः तर्हि आचार्यः वदति वृक्षादिकम्पन्न हेतुः। वृक्षाः यदा कम्पन्ते तदा तेन माध्यमेन ज्ञानं भवति यत् वायुः तत्र शनैः शनैः चलति, इतो वा तीव्रं तीव्रं चलति, तदा स्पष्टं भवति। तथैव अस्याः संस्कृतेः तत्र अस्तित्वस्य प्रतीतिः कथं भवति? तर्हि परम्पराबलात्, तत्र सभ्यताबलादेव अस्याः संस्कृतेः तत्र किं भवति? प्रतीतिर्भवति। इयं सभ्यता तत्र भाषा भूषा भोजनं भेषभागौ भंगी भक्तिर्भावना भावभागौ अंगानि स्युः संस्कृतेर्यानि तानि निर्दिश्यन्ते शास्त्रलोकाश्रयेण। तर्हि अनेन भाषा माध्यमेन, भूषा माध्यमेन, आचार माध्यमेन, व्यवहार माध्यमेन इयं संस्कृति किं भवति? स्पष्टा भवति। तर्हि आदौ अहम यदा दृष्टवान् हिंदू जैन बौद्ध यवन इत्यादिषु यत् माने या पर्व परंपरा विद्यते तेषु तत्र हिंदू पर्व परंपरा विशिष्टा परंपरा अस्ति। अहम हिंदू अस्मि एतदर्थं न कथयामि, अपि तु अहं दृष्टवान्, अहं वदामि, भवन्तः एकवारं पश्यन्तु। तत्र हिंदू पर्वषु तत्र तत्तत् प्रदेशेषु भिन्नं भिन्नं नाम, यतोऽपि तत्र मकर संक्रांतिः, इतोपि पोंगल, वसंत पंचमी, थाईपुषम, महाशिवरात्रि, तत्र होली अस्ति, नवरात्रि विद्यते, इतोपि तत्र
गंगौर पर्ग, मेवाड़ पर्ग, रामनवमी, महावीर जयंती, हनुमान जयंती, रथ यात्रा, गुरु पूर्णिमा, ओणम, रक्षाबंधन, कुंभ मेला, जन्माष्टमी, रामलीला, गणेश चतुर्थी, ब्रह्मोत्सव, पितृपक्ष, राम बारात, नवरात्र, दशहरा, महाकवि वाल्मीकि जयंती, करवा चौथ, देव उत्थानी एकादशी, धनतेरस, दीपावली, गोवर्धन पूजा, भाई दूज, रक्षाबंधन, छठ पूजा, इमानि पर्वाणि तत्र इतोपि तत्र इमानि तु प्रसिद्धानि तथापेक्षया तत्र लघु लघु रूपाणि अपि पर्वाणि विद्यन्ते। तत्र येषां पर्वणां किं भवति, तत्र गृहेषु महिलाः स्वरीत्या तत्र परिपालनं कुर्वन्ति। इतोपि पश्यन्तु, मुस्लिं मध्ये अहं दृष्टवान्, तर्हि तेषु पर्वषु किमस्ति, वारा वफात्, मिलाद नबी उल, अत्र फारिदा विद्यते मन्ये श्रोष्यति चेत् इतोपि तत्र परिष्कारः अपेक्षते चेत् कर्तुं शक्यते सा। वारा वफात, मिलाद नबी उन, जियार वाहिन शरीफ, हजरत अली का जन्मदिन, शब मिराजे, शब्बे बरात, जमात बिदाउल, ईद, रमजान इति रूपेण व्यवहारः। इतोपि तत्र ईद उल फितर एवं रूपेण तत्र अल्प भूतानि एव पर्वाणि तत्र प्राप्यन्ते। तत्र पर्वषु अहं दृष्टवान् अद्भुतमेव तत्र तात्पर्यं, तत्र परम्परायाः वैशिष्ट्यं तत्र नास्ति। कश्चित् तत्र नवी आगतवान् तेन नाम्ना, अथवा तत्र किं वदामि, एते यदि वदिष्यन्ति चेत् वरं, परन्तु यथा अस्माकं तत्र भारतीयानां परम्परा अस्ति, तादृशी परम्परा तत्र न उपलभ्यते अस्माकं दृष्ट्या। इतोपि तत्र पुनः गच्छामः सिख पर्वषु। सिख पर्व मध्ये तत्र गुरु गोविंद सिंह जयंती, इतोपि लोहड़ी, हुल्ला मुहल्ला अस्ति, शोदल मेला, गुरु रामदास जयंती, गुरु नानक जयंती, गुरुपूरब, गुरु ग्रंथ साहिब स्थापना। तत्र इमानि पर्वाणि मुख्य रूपेण तैः परिपाल्यन्ते। पुनः जैन पर्वषु, जैन पर्व मध्ये तत्र दीपावली इत्यस्य पालनं भवति, परन्तु दीपावली तात्पर्यं महावीर इत्यस्य जन्म अधिकृत्य ते किं कुर्वन्ति, दीपोत्सवं पालयन्ति। पुनः महामस्तक अभिषेक अस्ति, महावीर जयंती, पर्यूषण, एवं रूपेण तत्र चत्वारि पर्वाणि तत्र विद्यन्ते। पुनः चलन्तु, तत्र ईसाई पर्व विद्यते। जैन पर्वसु एवं तथा ईसाई मध्ये गुड फ्राइडे, ईस्टर, क्रिसमस एवं रूपेण तत्र तेषां दिनानि अपि निश्चितानि सन्ति। तर्हि ईसाईषु त्रीणि पर्वाणि अस्माभिः प्राप्यन्ते। पुनः बुद्धिज्म मध्ये लोसर, बुद्धिपूर्णिमा, हेमिस, गोमपा, इतोपि तत्र उलाम्बना इत्यादि रूपेण बौद्ध पर्वषु इमानि नामानि आगच्छन्ति। तर्हि अस्माकं या परंपरा अतीव समृद्धा परंपरा अहं तत्र अनुभूतवान्, दृष्टवान् अपि। इतोपि परिगणनं तु जातं, परन्तु परिगणनानन्तरं तत्र कारणं किमस्ति, कस्य देवस्य तत्र आराधना भवति, तया आराधनया किं फलं प्राप्यते, तस्याः आराधनायाः कः अधिकारी अस्ति, इमाः सर्वाः अपि अस्माकं शास्त्रेषु चर्चाः प्राप्यन्ते। यथा तत्र महाशिवरात्रि पर्व प्रतिवर्षं फाल्गुनमासस्य कृष्णपक्षस्य त्रयोदश्यां तिथौ परिपालितं भवति। अस्य तत्र प्रधानदेवता शिवः, इतोपि तत्र पार्वती। तत्र अत्रापि पार्वती अस्ति, तत्र देवी संबद्धः अयं कार्यक्रमः भवति। अस्मिन्नपि कार्यक्रमे तत्र भारतीय परंपरायाम् आराधनायाः यः परंपरा विद्यते, तस्यां परंपरायां नारीणां महद् योगदानमस्ति। पुनः नवरात्रि विद्यते। नवरात्रि मध्ये तु कन्यारूपेण स्त्रियः, तत्र स्त्रीणाम् इदं तत्र रत्नायमानं पर्व विद्यते, नवरात्रि पर्व, स्त्री पूजा। तत्र पश्चिम बंग राज्ये तु
विशिष्टा आसाम् उपस्थितिः भवति, दृष्ट्वा तत्र मोमुद्यते मनः, तर्हि अत्रापि नारीणां महद् योगदानं विद्यते। पुनः तत्र आरम्भात् एव अन्ते तत्र सिन्दूरक्रीडापर्यन्तं, सिन्दूरक्रीडा तु विशिष्टा परम्परा नारीणामेव, तत्र पुरुषाणां प्रवेशो अपि न भवति। तत्रापि सिन्दूरक्रीडासु विवाहितानां नारीणामेव तत्र प्रवेशः भवति। तत्र अन्यासां सामान्यानां नारीणां प्रवेशः सामान्यरूपेण न भवति। गच्छन्ति चेत् तत्र अनादरः कोऽपि न करोति, परन्तु सामान्यरूपेण विवाहितानां नारीणां तत्र परम्परा अस्ति। इतोपि सा परम्परा तत्र सामान्यरूपेण परम्परा सा नास्ति, अपि तु सा परम्परा अपि अतीव विशिष्टेन वस्त्रेण, विशिष्टेन शृङ्गारेण साकं तत्र उपस्थितिः भवति। पुनः इयं परम्परा तत्र जागृता भवति। इयं परम्परा तत्र आभारतम् एव नहि, आविश्वं, यतोहि भारतीया इयं परम्परा, अस्माकं भारतीयाः आविश्वं तत्र निवसन्तः सन्ति। ते ये यत्र कुत्रापि सन्ति ते भवतां तत्र बृहद् रूपेण न भवति, परन्तु लघुरूपेण स्वगृहे वा ते सततं पालयन्तः सन्ति। इतोपि नारीणां परम्परा विषये तत्र जीवितपुत्रिकाव्रतं विद्यते। पश्यन्तु, तत्र अस्माकं भारतीया या परम्परा, तत्र धार्मिकी या परम्परा, तस्यां धार्मिक्यां परम्परायां नारीणां कीदृशी तत्र स्थिति उपस्थिति वयं तत्र कथनस्य आवश्यकता नास्ति। तत्र वयं तु स्वगृहे एव तत्र पश्यामः। तत्र ज्ञानमपि न भवति, परन्तु गृहे कार्यक्रमाः चलन्ति। अद्य तत्र इदं पर्व अस्ति, तत्र इदं पर्व अस्ति, इतोपि किं भवति, तदनुकूलं भोजनस्य निर्माणं, तदनुकूलं वस्त्रकरणस्य वस्त्रकरणं, तदनुकूलं तत्र गृह परिष्कार परिच्छन्नता, तदनुकूलं मन्दिरस्य परिष्कार परिच्छन्नता। तत्र पश्यन्तु, पुरुषः जानाति न वा, स तु सर्वकारीय सेवायाम् अस्ति, तर्हि तत्र कार्यालये एव गत्वा किं करोति किं न करोति तस्य तदेव कर्म। परन्तु अस्माकं नारीणां या स्थितिः उपस्थितिः भवति तत्र अद्भुता भवति। इतोपि तत्र करवा चौथ पूजा अस्ति। करवा चौथ मध्ये तत्र इदमपि पर्व तत्र नारीणामेव पर्व विद्यते। तत्र पुरुषाणां सामान्यरूपेण उपस्थितिः भवति। तर्हि करवा चौथ चन्द्रम् उद्दिश्य पति संरक्षण व्रतं भवति। पुनः तत्र तीज व्रत पर्व भवति। तीज व्रत पर्व तत्र पत्युः संरक्षणार्थं तत्र आयुष्कामनया इमाः तत्र स्त्रियः किं कुर्वन्ति, परिपालयन्ति। इतोपि तत्र प्रतिप्रदेशम् एते कार्यक्रमाः, तत्र ये विस्तृताः कार्यक्रमाः, तेषां तु विस्तृतरूपेण सर्वत्र प्रायशः परिपालनं भवति। परन्तु प्रतिप्रदेशं भिन्नाः अपि कार्यक्रमाः इमाः स्त्रियः किं कुर्वन्ति, परिपालयन्ति। स्वरीत्या स्व आचारकुलव्यवहारेण इमाः किं कुर्वन्ति, परिपालयन्ति। तत्र एकं पर्व विद्यते, तत्र कुन्घुषु पर्व, तत्र बुन्देलखण्ड मध्ये कुन्घुषु पूर्णिमा विद्यते। तत्र बुन्देलखण्ड मध्ये गृहवधूनां तत्र किं भवति, पूजनं भवति, गृहवधूनां पूजनं भवति। पुनः घुट्ला इति त्यौहारः भवति राजस्थानप्रदेशे तत्र महिलाः तत्र एकत्रीभूय तत्र कुत्र कुम्भकारगृहं प्रति गच्छन्ति। गत्वा ततः घटक्रयणं कृत्वा तस्मिन् घटे पुनः ते किं कुर्वन्ति, तत्र छिद्रं कुर्वन्ति। छिद्रं कृत्वा पुनः तत्र दीपं स्थापयन्ति। दीपं संस्थाप्य पुनः गीतादिकं गायन्त्यः पुनः ते ताः गृहं प्रति आगच्छन्ति। तत्र एवं प्रतिप्रदेशं तत्र कार्यक्रमाः एवं रूपेण वदामि। पुनः मधुश्रावणी एकं पर्व विद्यते मिथिलाप्रदेशे। अत्र नवीनाः याः विवाहिताः युवत्यः भवन्ति ताः किं कुर्वन्ति, मधुश्रावणी तात्पर्यं तासु तत्र माधुर्यम् आगच्छेत् एतदर्थम् इदं पर्व तत्र पालितं भवति, मधुश्रावणी पर्व। तर्हि एवं रूपेण तत्र अन्तर्राष्ट्रीय स्तरे तु महिला दिवस इति आख्यस्य पर्वणः पालनं तु भवत्येव।
तत्र महिलानाम् आर्थिक स्थितिम् अधिकृत्य, राजनीतिक स्थितिम् अधिकृत्य, सामाजिक स्थितिम् अधिकृत्य तत्र विद्यमानाः याः समस्याः तासां समस्यानां समाधानं कर्तुं तत्र महिला दिवसस्य किं भवति 8 मार्चे परिपालनं भवति। अत्रैव तत्र पूर्तिः नास्ति। पुनः प्रति पर्व किं भवति, विशिष्टं भोजनं भवति। तत्र पर्व इत्यस्य परिपालनं तत्र यतोहि इदं सर्वम् अस्माकं संस्कृतिषु निहितं विद्यते, परन्तु संस्कृतिषु यद् निहितं विद्यते तस्य परिपालनं प्रकाशनं वा कथं भवेत् एतदर्थं तत्र इमाः सर्वाः अपि परम्पराः। यतोपि वदामि, इमाः याः परम्पराः विद्यन्ते तासां परम्पराणां कृते तत्र कुत्रापि अध्येतव्यं न भवति। तत्र परम्पराया चलति। माने स्त्रियः कुत्रापि तत्र विद्यालयं गत्वा न पठन्ति, परन्तु पारिवारिकीं स्थितिं, प्रादेशिकीं स्थितिं, सम्बन्धिनां स्थितिं दृष्ट्वा ताः किं कुर्वन्ति, परिपालयन्ति। तर्हि आहार व्यवस्था विषये प्रतिपर्व एव भिन्नं भिन्नं किं भवति, आहार व्यवस्था भवति। तर्हि व्यवस्था भवति नाम तत्र आधिक्येन निर्माणं भवति। निर्माणं कृत्वा पुनः तस्य प्रसादरूपेण अथवा भोजनरूपेण किं भवति, प्रसारणं तथा च दानं भवति। अनेन किं भवति, सम्बन्धेषु तत्र दार्ढ्यम् आगच्छति आदानप्रदानेन। इतोपि तत्र प्रति पर्व एव किं भवति, विशिष्टं पदार्थं याभिः निर्माय किं क्रियते, विस्तीर्यन्ते, प्रसार्यन्ते। इतोपि तत्र सहैव सन्तुलित आहारस्यापि व्यवस्था निमित्तम् इमाः किं भवन्ति, चिन्तिताः भवन्ति। आगच्छन्तु। तत्र बृहद्भूताः परम्पराः तु सन्त्येव, परन्तु आशु प्रतिदिनं भगवतः सूर्यस्य कृते जलदानं कोऽपि न वदति। परन्तु ग्रामक्षेत्रे भवन्तः गच्छन्तु तर्हि स्नानानन्तरं प्रातः काले अहं दृष्टवान्, यदि तत्र दन्तधावनं कृतवत्यः तदनन्तरम् इमाः किं कुर्वन्ति, आदौ तत्र मुखादिकं तत्र सम्प्रोक्ष्य आदौ भगवतः सूर्यस्य दर्शनं, पुनः तत्र स्नानानन्तरं सूर्यस्य कृते जलदानं, प्रतिदिनं मन्दिरदर्शनं, प्रतिदिनं तत्र परिष्कारपद्धतिः, गृहपरिष्कारपद्धतिः, जीवन स्थिरीकरणपद्धतिः। यावत् पर्यन्तं नारी जीवने नागच्छति तावत् पर्यन्तं तत्र जीवनं स्थिरं न भवति। यतोहि ये तत्र कर्मसु बहिः तिष्ठन्ति परन्तु पत्नी साकं न तिष्ठति चेत् तर्हि जीवनं तत्र किं भवति, व्यस्ततमम् एव भवति, तत्र किमपि स्थिरं न भवति। बहवः आचार्याः राजन्ते तादृशाः। तथैव भारतीयाः याः प्राचीनाः परम्पराः ताः सर्वाः अपि आसु दृष्टाः भवन्ति। आसु तात्पर्यं स्त्रीषु दृष्टाः भवन्ति। न हि केवलम् एतदेव, विवाहादिषु भवन्तः पश्यन्तु, विवाहक्रमे किं किं वस्तु अपेक्षितं भवति, कदा किं दाद्येयं भवति, कदा किं नेयं भवति, पुरुषाः न जानन्ति, परन्तु आसु तत्र अविच्छिन्ना परम्परा अस्ति। तत्र विवाहगमन काले कानि कानि वस्तूनि तत्र मञ्जूषासु तत्र संस्थाप्य नेतव्यानि सन्ति, तत्र आसु मनसि स्थिरमेव भवति। तदर्थं कुत्रापि लेखनादिकस्य आवश्यकता न भवति। तर्हि अयमपि एकः विशिष्टः क्रमः। इतोपि तत्र न हि केवलम् एतदेव, विवाहादिषु या पारम्परिकी परम्परा, ग्रामीण स्तरीया परम्परा, भवन्तः पश्यन्तु तत्र शास्त्रीया परम्पराः तु भवन्त्येव तत्र, परन्तु तासु परम्परासु ग्रामीण स्तरीयाः अपि परम्पराः अनुस्यूताः सन्ति। ताः परम्पराः शास्त्रेषु तत्र लिखिताः न सन्ति, परन्तु सा करोति, तस्याः या मने तत्र आसीत्, वरिष्ठा आसीत्, सा अपि कृतवती, तस्याः अपि कृतवती। तर्हि तेनैव क्रमेण एषा अपि किं करोति, परिपालयति। तत्र एषा अपि परम्परा ग्रामीणस्तरीया परम्परा। सम्बन्धीषु या दान प्रतिग्रह परम्परा,
यस्मिन् कर्मणि तात्पर्यं यत् पर्व आगच्छति तस्मिन् पर्वणि कस्मै किं देयमस्ति, कुतः किम् आगमिष्यति, कदा तत्र क्रयणं कर्तव्यम्, एतत् सर्वमपि आशां मनसि भवति। इतोपि तत्र वस्त्रधारणपरम्परा, तत्र प्रतिप्रदेशं भिन्नं भिन्नम् एव। यथा तत्र अत्र बङ्गप्रदेशे तत्र लालपाटा साड़ी चलति चेत् तर्हि आसां प्रदेशे मेखला चलति, तत्र उत्तरप्रदेशे एवमेव तत्र साटी प्रचलति। एवं प्रतिप्रदेशं यः विशिष्टक्रमः विद्यते तस्य क्रमस्य पुरुषः कदाचित् विस्मृतिमपि करोति, परन्तु स्त्री तस्मिन्नेव समये किं करोति, स्मारयति, भो इदम् अत्र न रोचते, तत्र अत्र एतद् दिनमस्ति, अस्मिन् दिने तत्र इदम् एव कर्तव्यम् इत्यादि रूपेण किं करोति, स स्मारयति। इतोपि यत् पर्व आगच्छति तत् पर्वणः प्राक् तस्य सर्वस्यापि कार्यक्रमस्य सिद्धता कथं भवति, सा सिद्धतामपि सम्पादयति। इतोपि तत्र नागपञ्चमी, अक्षय तृतीया, बसंत पंचमी, महालक्ष्मी पूजा, बिहु नृत्यम्। उत्कल प्रदेशे एकं पर्व विद्यते, राजा पावा इति पर्व विद्यते, तत्र स्त्रीणाम् इदं पर्व विद्यते। तत्र पृथिवीं तत्र रजस्वलां मत्वा कृषि सम्बन्धितमिदं पर्व। तर्हि इदमपि पर्व तत्र उत्कल प्रदेशे बहुधा परिपालितं भवति, स्त्रीनिमित्तम् एकं पर्व। एकं पर्व विद्यते, तत्र पृथिवीम् अधिकृत्य नार्यः शृङ्गारादिकं कृत्वा प्रतिवर्षं परिपालयन्ति। प्रायः इमाः सर्वाः अपि नारीषु एव दरीदृश्यन्ते, पुरुषेषु अत्यन्तम् अल्परूपेण। विश्वस्तरे एका दिनाः पर्व परंपरा, दिनाः विश्वस्तरे एका परंपरा अस्ति, दिनाः परंपरा। तस्यां परंपरायां नार्यः तत्र स्वच्छन्दरूपेण तत्र सर्वाः क्रियाः सम्पादयन्ते। तर्हि विश्वस्तरे इयं परंपरा अस्ति। सर्वेषु पर्वषु आसां नारीणामेव विशिष्टा भूमिका भवति। यदि इमाः न स्युः तदा पुरुषाणां पार्श्वे धनादि सत्त्वेपि परंपरा पालनं नैव सम्भवति। यतो हि आसु साहसं षड्गुणं भवति, प्रोक्तं च चाणक्येन साहसं षड्गुणं चैव। इतोपि तत्र वस्त्र श्रृंगार आभूषणादि धारणे वास्तविक रूपेण इमाः एव भारतीयां परंपरां निर्वहन्ति, पुरुषाणां कृते च प्रेरणां च प्रददति। दार्शनिक दृष्ट्या यद्यपि स्त्री पुरुषौ इत्युक्तिर्नास्ति, अत्र भौतिकं सर्वम् अस्माभिः विवेचितं, परन्तु दार्शनिक दृष्ट्या यदा उपस्थितिर्भवति तदा वेदांत दर्शने तत्र वस्तु अवस्तु रूपेण पदार्थानाम् उपस्थितिः, सांख्य दर्शने तत्र प्रकृति पुरुष रूपेण उपस्थिति। तर्हि संपूर्णं दृश्यमानमिदं जगत् तत्र प्रकृति विशिष्टमेव। तर्हि तत्र नारी, तस्मिन् दिने तत्र कार्यक्रमः आसीत्, तस्मिन् कार्यक्रमे तत्र नारीणां ह्रासः इत्यादि विषये ततः जनाः उक्तवन्तः। तर्हि अहं तत्र खण्डनं कृतवान्। तर्हि नारी इत्यस्य पुरुषः विरोधी, पुरुषस्य नारी विरोधी कोऽपि नास्ति। तत्र विरोधस्य स्थलं षड्रिपवः अस्माकम् अन्तः सो काम क्रोध लोभ मोह मद मत्सर इत्यादयः ये षड्रिपवः सन्ति, ते एव रिपवः किं कुर्वन्ति, तत्र विरोधं जनयन्ति। तत्र स्त्री पुरुषस्य, पुरुष स्त्री इत्यस्य तत्र विरोधी नास्ति। एका तत्र उत्थापितवती, तत्र आर्जिकर मध्ये या घटना जाता तां घटनाम् अधिकृत्य तदा अहम् उक्तवान्, किं तत्र नारी घटनायां सम्मिलिता नासीत्, सा उक्तवती आसीत्। तर्हि अहम् उक्तवान्, कथं नारी इत्यस्य पुरुषः विरोधी, नारी पुरुषस्य विरोधी, पुरुषः नारी इत्यस्य विरोधी, अथवा नारी नारी इत्यस्य विरोधी, पुरुषः पुरुषः इत्यस्य विरोधी कोऽपि नास्ति। तत्र स्वार्थः कारणं, लोभः कारणम् इत्यादीनि यानि कारणानि विद्यन्ते तानि एव कारणानि अधिकृत्य तत्र जगद्विरोधः। दार्शनिक दृष्ट्या तत्र यदा मानसिकी स्थिति उच्चा भवति तर्हि विरोधः, शत्रुता, इमे सर्वे पक्षाः तत्र अपगताः भवन्ति। इतोपि तत्र दार्शनिक दृष्ट्या तु इमाः परंपराः न सन्ति, यतो हि लोकव्यवहाराय एव इमाः परंपराः सन्ति। परन्तु लोकव्यवहारस्यापि समीचीनतया परिपालनं भवेत्। भगवता रामकृष्णेन प्रोक्तं
तत्र परम ज्ञान विशिष्ट सत्त्वेपि जगत वद एव आचरेत्। यतो हि जगदस्ति तर्हि जगति यथा व्यवहारः प्रचलति तथैव तत्र व्यवहारः कर्तव्यः। स्वधर्म पालनार्थम् एव सीता वनं गतवती। सीता तत्र शास्त्र निर्दिष्टं यत् माने विद्यते प्रतिपादितं विद्यते कर्म, तो स्त्रीणां तत्र पतिः एव सर्वं भवति इति रीत्या तत्र वनं गतवती। देवकी संतानोत्पत्ति माने संतानोत्पत्ति अपि तत्र परंपरागतम एकम कर्म विद्यते। तदर्थं देवकी भगवतः उत्पत्त्यर्थं स्त्री परंपरां तत्र पालयितुं माने पालयितुं कारागारे अपि गतवती सा। पश्यन्तु, कारागारे गत्वा अपि स्वकीयं धर्म प्रतिपालितवती। पुरुषार्थ चतुर्थ साधने आसामेव वैशिष्ट्यम्। कौशल्या, कैकेयी, सीता, अरुन्धती, गार्गी, मैत्रेयी, लोपामुद्रा, कुन्ती, गान्धारी, उत्तरा इतोपि तत्र शिक्षाक्रमेषु उपाध्यायिनी, उपाध्याया, घोषा, निवावरी, शिक्ता, विश्वाधारा, अपाला, रोमशा इत्यादयः स्त्रियः सन्ति तत्त्वदर्शिन्यः। तर्हि तत्त्वदार्शनिक क्षेत्रे अपि इतोपि लोकव्यवहारे अपि स्त्रीणां यद् योगदानं तद् योगदानं केवलम् अनुभवगम्यमेव। अनुभवगम्यादतिरिक्तं किमपि नास्ति। यतोपि तत्र विवादः, तत्र विवादस्य कारणमन्यत् नास्ति। तत्र विवादस्य कारणं तत्र किं भवति, अहङ्कारः एव भवति। यतोहि सा स्वस्मिन् अहङ्कारे भवति, पुरुषः स्वस्मिन् अहङ्कारे भवति। यदा तत्र अहङ्कारयोः परस्परं तत्र वैचित्र्यं भवति तत्र विवादः भवति। यदा ऐक्यं भवति तदा किं भवति, तत्र ऐक्यं भवति। इतोपि तत्र चलामः। अस्माकं या भारतीया परंपरा, सा भारतीया परंपरा चतुष्षष्ठी कला विशिष्टा परंपरा अस्ति। चतुष्षष्ठी कलासु भवन्तः पश्यन्तु, तत्र आशाम् एव अधिकारः, महान् अधिकारः नारीणामेव। तत्र इमाः तत्र वयं तत्र पश्यामः, तर्हि अस्माकं तु मध्ये मध्ये किं भवति, तत्र संस्कृतम् अधीत्यपि यथा संस्कृतज्ञानां तत्र धौतवस्त्रधारणं, तत्र कञ्चुकवस्त्रधारणं, दुपट्टाधारणम् इत्यादि कश्चन क्रमः, तत् पोशाक् इति वक्तुं शक्नुमः। परन्तु स्त्रीषु परित्यागः नास्ति। भवन्तः पश्यन्तु, परम्परा परिपालने यदि कापि तत्र बङ्गप्रदेशीया स्त्री अस्ति तर्हि विवाहानन्तरं सङ्घचूडा तस्याः हस्ते भवति, इतोपि तत्र सिन्दूरं मस्तिष्के भवति, इतोपि तत्र ग्रीवायां तत्र किं भवति, मंगलसूत्रं भवति, सर्वं तत्र भवति। परन्तु किं भवति, पुरुषः आत्मानं तत्र परिवर्तयति, परन्तु स्त्रियः न परिवर्तयन्ति। तत्र परंपरा परिपालने तत्र तासां महद् योगदानं विद्यते। एवमेव तत्र यदा विशिष्टं पर्व परिपालितं भवति तस्मिन् पर्वणि तु ताः अवश्यरूपेण स्वकीयं वस्त्रं तत्र धारयन्ते वा। तत्र तासु मनसि विचिकित्सा न जायते, परन्तु पुरुषेषु विचिकित्सा भवति, किं वा धारयामि किं वा न धारयामि। एवं रूपेण अस्माकं या चतुष्षष्ठी कलाः, तासु कलासु गीतं, वाद्यं, नृत्यं, नाट्यं, प्रेक्ष्यं भवन्तः पश्यन्तु, तर्हि स्त्रीणामेव परम्परा अस्ति। तर्हि स्त्रीणां परम्परा संरक्षणे यद् योगदानं तस्य योगदानस्य कृते शब्दः एव नास्ति, अनुभवः एव केवलं तत्र कारणमस्ति। यतो किं भवति, वयं तु न चिन्तयामः, अस्माकं तत्र दोषाः। तत्र किं भवति, उदरपूर्ति पुनः कर्म, उदरपूर्ति पुनः कर्म, अस्मिन्नेव कर्मणि तत्र प्रवृत्तिर्भवति निवृत्तिर्वा भवति। परन्तु नार्यः तत्र किं कार्यं कदा सम्पादनीयं, कदा कर्तव्यं वा, तासु दृष्टिषु सर्वथा स्थिरता भवति। इतोपि अहं वदामि, तत्र यदा मनसि उद्विग्नता भवति, महान् संकटकालः भवति, तस्मिन्नपि काले कान्तासम्मित उपदेशयुगे युजे इति तत्र मठेन प्रोक्तं तद्वचनं वास्तविकरूपेण आदौ तत्र प्रतीतिर् न भवति, परन्तु अनन्तरं यदा कदा तत्र समस्याः आगच्छन्ति तस्मिन् काले ताः यथा उद्बोधं कुर्वन्ति तर्हि तम उद्बोधं श्रुत्वा तत्र मनश्शान्ति जायते। सत्यं भो, एषा तु वदति एवं नहि, एवं रूपेण नहि, एवं रूपेण भवितुं शक्नोति, तर्हि तत्र शान्तिः प्राप्तिः भवति इत्यादि रूपेण किं वदामि, तो यथा यथा तत्र जीवनं गच्छति तथा तथा अनुभवः आगच्छति। आगते अनुभवे तत्र व्यक्तीनां, नारीणां माने पत्नी इत्यस्य वा किं भवति, तत्र वैशिष्ट्यं मनसि आगच्छति।
इत्यादि रूपेण तत्र नारीणां महद्वैशिष्ट्यं किं वदामि तत्र षष्ठीकलाः सन्ति। यदि तत्र इदानीं तत्र कालः परिपूर्णः अस्ति तर्हि भवन्तः एकवारं पश्यन्तु। तत्र अद्य कथनस्य कृते अस्माकम् आचार्याः बुद्धेश्वरषडङ्गिवर्याः तत्र अवसरं दत्तवन्तः। तेभ्यः तत्र हार्दिकरूपेण तत्र अहं धन्यवादं विकीर्य अत्रैव स्वकीयां वाचां विरमामि। तत्र पुनः अग्रे देशां यदा कदा आदेशः भविष्यति तत्र स्वज्ञानेन पुनः उपस्थिताः भविष्यामः। धन्यवादः आचार्याः। धन्यवादाः आचार्याः। वस्तुतः अस्माकम् आधारपुरुषाः शाब्दिकाः वैयाकरणाः इति हेतोः तेषां व्याख्यानस्य प्रारम्भे वयं श्रुतवन्तः यथा व्याकरणस्य नियमः वर्तते वाक्यार्थबोधे पदार्थबोधः कारणम् इति हेतोः अस्माकं आलोचनायाः यः विषयः आसीत् भारतीय ज्ञानपरम्परायाः संरक्षणे नारीणां योगदानम्। अस्मिन् विषये ते सम्यक् आलोचितवन्तः। तत्र यथा वैयाकरणः सूत्रव्याख्यानसमये तत्र सूत्रे कति पदानि सन्ति, पदानां का विभक्ति, तत्र कः समास, एवं प्रकारेण पदानां कथं निष्पत्तिर्भवति तथैव अत्र अस्माकम् आधारपुरुषाः सुधाकरमिश्र महोदयाः आदौ तत्र विषय यः वर्तते तस्य तत्र जो माने योगदानं नारी तत्र एवं प्रकारेण तत्सर्व माने समेषां पदानां तत्र व्याख्यानम् अत्र उपस्थापितवन्तः। पुनश्च अस्मिन् प्रसंगे तत्र भारतवर्षस्य नामकरणं कथं भरतेन चिह्नितं वा भरतेन प्रोक्तं, जम्बूद्वीप इति भारतवर्षस्य नामान्तरं, भरतस्य गोत्रापत्यम्, एवं प्रकारेण भारतवर्षस्य नामकरण विषये ते अत्र उपस्थापितवन्तः। परम्परा अतिशयेन प्रीणाति इति एवं प्रकारेण ते अत्र व्युत्पत्तिं प्रदर्शितवन्तः। संरक्षणं संरक्ष ल्यूट् इति कथं निष्पद्यते संरक्षण शब्दस्य। पुनश्च नारी शब्दस्य व्युत्पत्ति विषये ते अत्र महती तत्र बहु चर्चा महोदयैः कृता। यतोहि यथा तत्र स्त्रीलिङ्गे शब्दानां प्रतिपादनार्थं मुख्यतः 8 प्रत्ययाः सन्ति, परन्तु केचन शब्दाः सन्ति यथा मातृशब्दाः। मातृशब्द तत्र प्रत्ययस्य व्यवहारो नास्ति, तथापि स्त्रीबोधकः अयं शब्दः। तथैव तत्र कस्य शब्दस्य कः वा कस्य शब्दस्य किं लिङ्गम् अस्मिन् विषये स्वयं भाष्यकारोऽपि तत्र भाष्यकारस्य भ्रान्तिः दृश्यते वा तत्र सन्देहः दृश्यते इति हेतुः भाष्यकारेण उक्तं तत्र लिङ्गम् अशिष्यं लोकाश्रयत्वा लिङ्गस्य इति हेतुः। पुनश्च तत्र लौकिकलिङ्गविषये शास्त्रीयलिङ्गविषये यथा तत्र ते उक्तवन्तः स्तनकेशवती नारी स्यात् लोमश पुरुषः स्मृतः। एवं प्रकारेण यदि लौकिकलिङ्गम् आश्रित्य तत्र नारीपुरुषाणां भेदं वयं कुर्मः तर्हि खट्वादि पदेषु अस्य समन्वयः न भवेत् इति हेतुः नारीपदस्य कथं सिद्धिर्भवति अस्मिन् विषये ते सम्यक् अत्र उपस्थापितवन्तः। अर्थात् नोः धर्म वा नरस्य धर्म नारी एवं प्रकारेण ते अत्र उपस्थापितवन्तः। अत्र निर्नरयोर्वृद्धिश्च इति वार्तिकेन तत्र ङिन् प्रत्यये कथम् उपधया वृद्धौ नारी शब्दस्य निष्पत्तिर्भवति ते अत्र सम्यक् उपस्थापितवन्तः। इदानीं ते उपस्थापितवन्तः का नाम भारतीय परम्परा, तत्र जस्याः परम्परायाः संरक्षणस्य आवश्यकता वर्तते न वा, तत्र पूर्व विशिष्ट परम्परा वा संस्कार परम्परा आत्मन शुद्धि वा शरीरस्य शुद्धि करणार्थम् अस्माकं भारतवर्षे तत्र बहूनि पर्वाणि तत्र अनुष्ठीयन्ते। तत्र गर्भाधानतः आरभ्य अन्त्येष्टिं यावत् ये अस्माकं भारतीय परम्परायां संस्काराः सन्ति ते अत्र आलोचितवन्तः। विवाह संस्कारं तत्र पुनश्च ते आध्यात्मिकी परम्परा विषये ते सम्यक् आलोचितवन्तः। तत्र अर्चना वर्तते, पूजन विधि वर्तते, पंच यज्ञाः, तत्र नारीणां तत्र कथं योगदानम् अत्रैव अत्र पूजन विधौ
अर्चना विधौ तत्र मुख्यतः नारीणां महती भूमिका वर्तते, तेषां कथनस्य आशयः वर्तते। तत्र भारतीय संस्कृति का इति प्रश्नम् उत्थाप्य ते संस्कृति इत्यस्य अर्थम् इदम् इत्थम् इति वक्तुं न शक्यते ते प्रतिपादितवन्तः। तत्र त्यागप्रधाना भवति भारतीया संस्कृति, यथा ईशावास्य उपनिषदि उक्तं तेन त्यक्तेन भुञ्जीथा मा गृध कस्यचित् धनम्। कदा इयं संस्कृति प्रारब्धा न कोऽपि वक्तुं शक्यते। परम्परावशात् वा परम्परा बलात्, सभ्यतायाः बलात् अस्माकं संस्कृति कदा प्रारब्धा अभूत् केवलं वयम् अनुमातुं शक्नुमः, अन्यथा इदम् इत्थमिति अङ्गुलिनिर्देशेन वयं वक्तुं न पारयामः। तत्र हिन्दुधर्मे तत्र यानि पर्वाणि सन्ति तेषां विषये, तेषां पर्वणां विषये ते अत्र सम्यक् उपस्थापितवन्तः। अस्मिन् प्रसङ्गे ते मुसल्मान् धर्मेषु माने कति पर्वाणि, सिख धर्मे कति संप्रदाय, सिख संप्रदाय कति पर्वाणि, जैन पर्वाणि, तत्र ईसाई पर्वाणि यथा गुड फ्राइडे, क्रिसमस इति एवं प्रकारेण सर्वेषु संप्रदायेषु कानि कानि पर्वाणि तत्र भारतवर्षे परिपाल्यन्ते, अस्मिन् विषये अपि ते सम्यक् उपस्थापितवन्तः। पुनश्च अस्माकं हिन्दू परम्परायां यथा बहूनि पर्वाणि परिपाल्यन्ते, महाशिवरात्रि तत्र आराध्य देवो भवति भगवान् शिवः, पार्वती, अत्र पार्वती इति प्रकृतिस्वरूपा। पुनश्च नवरात्रि मध्ये कथं स्त्रियः पूजा भवति, कुमारी पूजा भवति, अस्मिन् विषये ते उक्तवन्तः। पश्चिमबङ्गे दुर्गापूजा समये कथं सिन्दूर क्रीडा भवति, अस्मिन् विषये ते अपि सम्यक् ज्ञातवन्तः। अत्र यतोहि ते इतः पूर्वम् अस्माकम् अत्र पश्चिमबङ्गे एव कार्यं कुर्वन्ति स्म। पुनश्च पर्वानुकूलं वस्त्रं, खाद्यम् अस्माकं समेषां गृहे निर्माणं भवति। कस्मिन् पर्वणि वा तत्र किं खाद्यं तत्र निर्मातव्यम्, अस्मिन् विषये ते अत्र आलोचितवन्तः। तथा कर्वाचौथ इति व्रते यत्र चन्द्रमुद्दिश्य पूजा विधीयते। तत्र कुन्घुषु पर्व यत्र पूर्णिमायां गृहवधूनां पूजनं भवति। तत्र मधुश्रावणी पर्व वर्तते। महिला दिवस माने अत्र परिपाल्यते 8 मार्च मध्ये, तत्र स्त्रीणां सामाजिक स्थिति, आर्थिक स्थिति अस्मिन् विषये तत्र चर्चा भवति। न केवलं भारतवर्षे अपितु समग्रे विश्वे अयं दिवसः परिपाल्यते। पुनश्च सूर्यस्य कृते जलदानं ग्रामीणानां एक महत् पर्व वर्तते। तत्र ते कुर्वन्ति वा सा करोति अहमपि करिष्यामि इति परम्पराम् अनुसृत्य तत्र ग्रामीणाः स्त्रियः तत्र कुर्वन्ति। वस्त्रधारण परम्परा, वस्त्रदान परम्परा, एतत् सर्वं साधारणतः स्त्रियः प्रधानतया कुर्वन्ति। पुरुषाः साधारणतः विस्मृताः भवन्ति, ते अन्य कर्मणि व्यस्ताः सन्ति। इति हेतुः भारतीय परम्परा संरक्षणे वा भारतीय ज्ञान परम्परा संरक्षणे नारीणां महत् योगदानम् अस्ति इत्यत्र नास्ति सन्देहस्य लेशः। पुनश्च उत्कल प्रदेश कथन प्रसंगे ते रज पर्व इति पर्व उपस्थापितवन्तः। यथा तत्र उत्कलीयानां विश्वासः वर्तते पृथ्वी रजस्वला भवति। यथा 5 दिवसं यावत् रजस्वला स्त्री अस्पृश्या भवति, तथैव पृथिव्यां किमपि बीजवपनं तस्मिन् समये न भवति। अस्मिन् प्रसंगे ते सम्यक् आलोचितवन्तः। पुनश्च दार्शनिक दृष्ट्या अपि नारीणां योगदानम् अस्मिन् विषये ते अत्र उपस्थापितवन्तः। अस्मिन् विषये सीतायाः वनगमनं, सीता कथं वनं गतवती, अस्मिन् विषये अस्माकं नाट्यकार भासोऽपि अत्र कारणं सम्यक् प्रदर्शितवान्। तत्र अनुचरति शशाङ्कं राहुदोषे पितारा, एवं प्रकारेण व्रजतु चरतु नाथ भर्तृनाथ हि नर्जिः, एवं प्रकारेण अस्माकं भारतीय संस्कृति वर्तते। पुनश्च अस्माकं वेदे दर्शने गार्गी, मैत्रेयी, विश्ववारा, लोपा, मुद्रा आसां विषये अस्माकम् आधारपुरुषाः सम्यक् अत्र उपस्थापितवन्तः। पुनश्च चतुष्षष्टि कला विषये अत्र सम्यक् अत्र अस्माकम् आचार्याः उपस्थापितवन्तः। चतुष्षष्टि कलानाम्
उपयोगः साधारणतः स्त्रियः कुर्वन्ति, यथा स्त्रीणां योगदानं तत्र वेशभूषादिकं खाद्यनिर्माण प्रसङ्गे तत्र पर्व पालन प्रसङ्गे अत्र नारीणां महत् योगदानं वर्तते इत्यत्र नास्ति सन्देहस्य लेशः। अत्र बहु वक्तव्यं बहु कथनम् आसीत्, परन्तु अस्माकं समय अभावात् ते अत्रैव समाप्तवन्तः। अस्तु, मन्ये अत्र अद्य जे अस्माकं सर्वे श्रोतारः शोध छात्राः अत्र सन्नद्धाः सन्ति, संयोजिताः सन्ति, तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतुः महोदयानां कृते अहं व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञताम् उपस्थापयामि। अस्तु, अद्य अस्माकं कार्यक्रमे जे सर्वे योगदानं कृत्वा इमं कार्यक्रमं सफलं कृतवन्तः ते भवन्ति अरविन्द तिवारी महोदयः, अतनु आढ्य महोदयः, बादल देव शर्मा अस्माकं शोध छात्रः, विश्वनाथ महातो दिल्लीतः रेकॉर्डिंग प्रभृतिकं कार्यं यः करोति, पुनश्च चंदन महांती अस्माकम् आचार्यः धर्मानंद राउत महोदयः दिल्लीतः संयोजिताः सन्ति, लाल बहादुर शास्त्री केंद्रीय संस्कृत विश्वविद्यालयात्, डॉक्टर सुनेली देई महोदयः गंगाधर मेहर विश्वविद्यालयतः, पुनश्च अस्माकं फरीदा मोल्ला जीएस चौधरी पाटलिपुत्रतः संयोजिताः सन्ति, इंद्र कृष्ण कुमार मन्ये केरलतः संयोजिताः सन्ति, पुनश्च महेश मणिपुरतः, पुनश्च अस्माकं पूर्णचंद्र उपाध्याय महोदयाः अत्र संयोजिताः सन्ति, मातृकल्पः सावित्री सत्पथी महोदयाः, संतोष ओराव, शीश मोहम्मद, अपि च अत्र अस्माकं उमाकान्त पंडा महोदयः जे भवन्ति अस्य कार्यक्रमस्य निर्देशकाः, एते सर्वे उपस्थिताः सन्ति। इति हेतुः अस्माकम् आचार्यः किशोरचन्द्र पाढी महोदय अपि संयोजिताः आसन्। इति हेतुः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अपि च आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति यदि काचित् सूचना वर्तते इदानीम् अहम् अनुरुन्धे अस्माकं आचार्यान् बुद्धेश्वर षडङ्गी महोदयान् ते कृपया अत्र सूचयन्तु। अस्तु, धन्यवादाः प्रशांत कुमार महला महोदयः। अत्र तु इदानीं तु किं न कुम्भोत्सवः चलति। कुम्भोत्सवे सरस्वती तु अदृश्या भवति, किन्तु अहं चिन्तयामि अद्य व्यासश्री परिवारे कदाचित् शब्दशास्त्रस्य एव महाकुम्भः चलति। किमर्थम् इति कृते एकत्र अस्माकं सुधाकर मिश्रवर्यः येषां मुखारविन्दात् केवलमेव पातञ्जल जलम् आगच्छति, अपरे तु अत्यंत शास्त्र बोध क्षम संपन्ना शुद्धात्मा पुरुष रूप गंगा मूर्ता प्रशांत कुमार महला। पश्यन्तु, विषयस्य उपस्थापनं यथा भवति, यथा रोचकं भवति, तस्य उपरि परिशीलनमपि तथा रोचकम्। अतः उभयोः मिश्रणं तु जातं। सरस्वती तत्र कुंभे अदृश्या, किन्तु अत्र पश्यन्तु उभयोः सरस्वती अस्माकं तु श्रवणगोचरा। अतएव कदाचित् तस्मात् कुम्भस्नानात् अत्र अस्माकं ज्ञानकुम्भे जे स्नानम् अद्य कृतवन्तः स एव धन्याः। अस्तु, तर्हि आगामिनि भानुवासरे पुनश्च पश्यामः। अनेनैव प्रकारेण भारतीय ज्ञान परम्परायाः नवीन विषय मुररीकृत्य आयोजनं भविष्यति। अत्र व्यासश्री पटले वयमपि करिष्यामः। मन्ये अस्माकं समन्वयक महोदयः लेफ्ट अभवन्। अस्तु, तर्हि इदानीं वयं सर्वे अनम्यूट कृत्वा विश्व कल्याणार्थं प्रार्थनां कुर्मः। सर्वे
हा महोदय आगतवन्तः यदि किमपि वक्तव्यमस्ति तर्हि उपस्थापयन्तु। भवान् म्यूट् अस्ति षडङ्गी सर, भवान् म्यूट् अस्ति। दयानिधि, हाँ दयानिधि महोदयानां या उक्ति अस्माकं संस्कृतस्य कृते पार्लियामेंट मध्ये जातं तस्य विरोधार्थम् एव अपि च वाचस्पति महोदयानां संशनार्थम् अत्रैव एक संवादशाला वयं करिष्यामः इति अहं चिन्तयामि। यदि स्यात् आगामिनि भानुवासरे तस्य उपरि एव चर्चा भविष्यति। तदपि माने अज्ञानिनां सत्पुरुषेषु निंदा अयमेव विषय भविष्यति शास्त्रीय परंपरा। अतः सापि भारतीय ज्ञान परंपरा भवति, तस्मिन् विषये चर्चां करिष्यामः अथवा अन्यत् किमपि। अस्तु तर्हि इदानीं शान्तिपाठस्य कालः समागतः। अस्माकं पण्डा महोदयाः सन्ति, अतः सम्प्रार्थ्यन्ते तिवारी महोदयाः अपि समागताः सन्ति। ओ बहु शोभनं। वस्तुतः विदुषां समवायः गंगा स्नानं विवल तावत् वयम् अनुभवामः। अच्छा तर्हि उमाकान्त श्रीगुरुभ्यो नमः। हरि ओम। देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांतिः, वनस्पतय शांतिः, विश्वे देवा शांतिः, ब्रह्म शांतिः, सर्वं शांतिः, शांतिरेव शांति, सामा शांतिरेधि। ओम शांतिः शांतिः शांतिः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वेभ्यो नमो नमः। अस्तु सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं वयं तावत् प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् भाग्भवेत्। ॐ शान्तिः शान्तिः। जयतु भारतम, जयतु संस्कृतम, जयतु अनुसंधानम, जयतु व्यासायनम। व्यासायनम। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। अस्तु तर्हि आगामिनि भानुवासरे अस्माकं तु संवादशाला भविष्यति। संवादः नाम वस्तुतः अज्ञानिनां दोषात् कथं ज्ञानिनः पीडिताः भवन्ति